येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। हठशब्दानुशासनम् अथ माहेश्वराणि सूत्राणि उनर् लुक् ए ओङ्गयौ छय वरट् लण् निमगणनं जभै घडदश जबघडदश खप चट चटतौ कपैषसरहल् इति माहेश्वराणि सूत्राणि अथ अष्टाध्यायी सूत्रपाठः। षष्टोऽध्यायः द्वितीयः पादः। वैष्णवी अस्ति वा? गौस्सादसादिसारथिषु गौस्सादसादिसारथिषु कुरुगार्हपतरिक्तगुर्वसूतजरत्यश्लीलदृढरो दृढरूपा पारे वडवा दृढरूपापारेवडवा तैतिलकद्रूः पण्यकम्बलोदासीभाराणाञ्च चतुर्थी तदर्थे अर्थे कृते च कर्मधारये निष्ठा अहीने द्वितीया तृतीया कर्मणि गतिरनन्तरः तादौ च नीतिकृत्यतौ तवैचान्तश्च युगपत् अनिगन्तोञ्चतौ वप्रत्यये न्यधी च ईषदन्यतरस्याम् हिरण्यपरिमाणन्धने प्रथमोचिरोपसम्पत्तौ कतरकतमौ कर्मधारये आर्यो ब्राह्मणकुमारयोः राजा च षष्ठी प्रत्येनसि कृते नित्यार्थे ग्रामशिल्पिनी राजा च प्रशंसायाम् आदिरुदात्तः सप्तमीहारिणौ धर्म्ये हरणे युक्ते च विभाषाध्यक्षे पापञ्चशिल्पिनि गोत्रान्ते वासि मानवब्राह्मणेषु क्षेपे
गोत्रान्ते वासि माणव ब्राह्मणेषु क्षेपे गोत्रान्ते वासि माणव ब्राह्मणेषु क्षेपे अंगानि मैरेये अंगानि मैरेये अंगानि मैरेये भक्ताख्यास्तदर्थेषु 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 गोबिडालसिंहसैन्धवेषूपमाने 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 अकेजीविकार्थे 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 प्राचाङ्क्रीडायां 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 अणिनियुक्ते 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 शिल्पिनि चाक्रियः शिल्पिनि चाक्रियः शिल्पिनि चाक्रियः संज्ञायां च संज्ञायां च संज्ञायां च गोतन्तियवं पाले गोतन्तियवं पाले गोतन्तियवं पाले निनि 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 उपमानं शब्दार्थप्रकृतावेव उपमानं शब्दार्थप्रकृतावेव उपमानं शब्दार्थप्रकृतावेव युक्ताः युक्तारोह्यादयश्च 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 उत्तमं धन्यवादाः धन्यवादाः।